इदं सुरूपं तथा वा कलत्रं यशश्चारुचित्र धनं मेरुतुल्यम् मनश्चेन लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम् अजो महार्हस्वाभाव्यो जितामित्रः प्रमोदनः आनन्दो नन्दनो नन्दः अत्यधर्मा त्रिविक्रमः अजः इति तत्र आद्यं नाम न जायते इति अजः जननरहितः इत्यर्थः अथवा अशब्दस्य विष्णुः इत्यर्थः अह विष्णुः तस्मात् जायते तस्मात् जातः इत्यर्थे अजः इति शब्दः कामः इत्यर्थः अथवा ब्रह्मा इत्यर्थः चतुर्मुख ब्रह्मा प्रजापतिः इत्यर्थः इत्यादि अर्थाः अजशब्दस्य अस्यां व्युत्पत्तौ लभ्यन्ते तदानीं तत् तादात्म्यारोपं कृत्वा साक्षात् भगवान् अजशब्देन उच्यते इति वा वक्तव्यम्। अजाय नमः। तदनन्तरं महार्हः इति महपूजायाम् इति धातुः पूजाम् अर्हति तमर्हति इति महार्हः महपूजायाम् इति धातोः अच् प्रत्यये महः इति शब्दो लभ्यते तं महम् अर्हति पूजाम् अर्हति इति महार्हः अर्ह धातोः अच् प्रत्ययः महार्हः इति शब्दो जायते महार्हाय नमः। तदनन्तरं स्वाभाव्यः अभाव्यः इति शब्दः भूधातोः निजन्तं कृत्वा भावयति इति कृत्वा ततः यत्प्रत्यये भाव्यः इति भवति तस्य विपरीतं मनिसमासं कृत्वा अभाव्यः इति अनिष्पाद्यः अनुत्पाद्यः इत्यर्थः भवति। त्वेन अनुत्पाद्यः त्वेन अभाव्यः स्व अभाव्यः इति विग्रहो वक्तव्यः। स्वभावेनैव अभाव्यः इत्यर्थः। नित्य निष्पन्नस्वरूपत्वात् कथमपि उत्पादनीयो न भवति। यस्य स्वरूपं कथमपि उत्पादनीयं न भवति स भगवान् स्वाभाव्यः इति उच्यते इति व्याख्यानम्। स्वाभाव्याय नमः। तदनन्तरं जितामित्रः इति जिता अमित्रा येन सह जितामित्रः इति विग्रहः। तत्र अमित्र शब्देन रागद्वेषकामक्रोधादयः ये शत्रवः अन्तःशत्रवः ते अमित्रशब्देन अत्र ग्राह्याः भवन्ति। अन्तःस्थिताः अरयः इति एते व्यवह्रियन्ते कामक्रोधादयः कामक्रोधलोभमोहमदमात्सर्याणि एतेषाम् अन्तःशत्रवः इति नाम तेषामेव अमित्रशब्देन अत्र ग्रहणं। तर्हि जिताः अमित्राः येन सह जितामित्रः एते विपरीतविकाराः अस्माकम् अश्रेयस्कराः विकाराः येन जिताः भवन्ति येन नाशिताः भवन्ति सः भगवान् जितामित्रः इति शब्देन स्तूयते। जितामित्राय नमः। प्रमोदनः इति तदनन्तरं नाम प्रमोदयति इति प्रमोदनः। मुदहर्षे इति धातोः कर्तरि ल्युट् प्रत्यये मोदनः इति भवति। उपसर्गं पूर्वं योजयामश्चेत् प्रमोदनः इति लभ्यते। प्रकर्षेण मोदयति ये भक्ताः तान् वरप्रदानेन विशेषेण मोदयति भगवान् इति प्रमोदनः इति शब्दस्य अर्थः। तदनन्तरम् आनन्दः इति आनन्दो ब्रह्मेति व्यजानात् इति श्रुतिरेव वदति। तस्मात् साक्षात् आनन्दस्वरूपत्वादेव आनन्दः इति संज्ञया स्तूयते। नन्दधातुः घञन्तशब्दः आ इति उपसर्गपूर्वक नन्दधातोः भावार्थे घञि प्रत्ययं कृत्वा आनन्दः इति शब्दो निष्पादनीयः। आनन्दाय नमः। ततः परं नन्दनः इति नन्दयति इति नन्दनः नन्दयति तोषयति लोकान् तोषयति इति नन्दनः नन्दधातोः ण्यन्तं कृत्वा ल्युप् प्रत्ययः ल्युः नन्दनः इति भवति। नन्दनाय नमः। अतः परम् अनन्दः इति
नन्दनो नन्दः अनन्दः इत्यत्र पूर्ववदेव नन्दधातोः घञि प्रत्यये नन्दः इति शब्दो भवति। तं शब्दं स्वीकृत्यापि व्याख्यानं कर्तुं शक्यते। तर्हि तत्र पक्षद्वयं नन्दः इति नाम इति एकः पक्षः अथवा अनन्दः इति वा द्वेधा पदच्छेदः सम्भवति। नन्दः इति पक्षे समृद्धः इत्यर्थः। अनन्दः इति यदा वक्तव्यं तर्हि यस्य वैषयिकः नन्दः नास्ति सः आनन्दः, यस्य विषयसम्बन्धी नन्दः नास्ति, क्षुद्रानन्दः यस्य न वर्तते सः आनन्दः इति भगवान् स्तूयते। नन्दाय नमः अथवा आनन्दाय नमः। तदनन्तरं सत्यधर्मा, सत्यः धर्मः यस्य सः सत्यधर्मा, सत्यं धर्मः यस्य सः सत्यधर्मा इति वा। धृञ्धातोः मन् प्रत्यये धर्मशब्दः बहुवारम् उक्तः। सत्यशब्दोऽपि पूर्वं बहुवारम् आगतः। सत्यज्ञान आदयः धर्माः स्वरूपभूताः यस्य भगवतो वर्तन्ते स भगवान् सत्यधर्मा इत्युच्यते। सत्यादयो धर्माः यस्य सः सत्यधर्मा अथवा सत्यमेव धर्मः यस्य सः सत्यधर्मा इत्यादि। धर्मशब्दात् अनिच् सत्यधर्मणे नमः। तदनन्तरं त्रिविक्रमः इति अन्तिमं नाम। त्रयो विक्रमाः यस्य सः त्रिविक्रमः। इदं पूर्वमेव आगतं। विक्रमाः अत्र पादनिक्षेपाः ग्राह्याः। भगवतः वामनावतारे पादं निक्षिप्य समस्तं भुवनं सङ्गृहीतवान् इति वर्तते कथा। तदनुसारेण भगवतः त्रयः विक्रमाः भवन्ति। तद्वान् त्रिविक्रमः अथवा त्रयो वेदाः अत्र त्रिशब्देन ग्राह्याः। त्रीन् क्रमते इति त्रिविक्रमः। त्रीन् क्रमते, त्रीनपि वेदान् अयं क्रमते प्रविशति इत्युक्ते त्रयी प्रतिपाद्य, त्रय्याम् इत्युक्ते त्रिषु वेदेषु प्रतिपाद्यः, साररूपेण प्रतिपाद्यः भगवान् इति कृत्वा त्रिविक्रमः इति उच्यते इति योजनीयं। वि उपसर्गपूर्वक क्रमधातोः कर्मणि अण् प्रत्ययः, कर्मणि अण् प्रत्ययः त्रिविक्रमः इति। त्रिविक्रमाय नमः।